ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्या ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरेन् समरे विजयेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्दनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो दनधक्कालो यमः सोमोह्यपां पितरो वसवः साध्या यश्विनौ मरुतो मनुः वायुर्वह्नि प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्यखगपूषाघभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेतादिवाकरः हरिदश्वासहस्रार्चि सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भु त्वष्टा मार्ताण्डकोऽशुमान् हिरण्यगर्भः शिशिर तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदि ऋग्यजुस्सामपारगः घनावृष्टिरपामित्र आतपी आतपीमण्डली मृत्यु पिङ्गलः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नम पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्षसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोग्नाय हिमग्नाय शत्रुघ्नाय मितात्मने देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिज्ञाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभौ पायत्येष तपत्येष वर्षत्येष गवस्तिभिः एष जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्चक्रतवश्चैव क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्त्वयि न काग्र देवदेवं जगत्पतिम् एतत् त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यदागतम् एतच्छ्रुत्वा महातेज नष्टशोको भवत्तदा धारयामास सुप्रीत राघवप्रयतात्मवान् आदित्यं प्रेक्ष्य जप्पा परं हर्षमवाप्तवान् त्रिराचम्यः शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ निरीक्ष रामं मुदितमनाः परमं प्रहुष्यमानः निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति इति श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे पञ्चाधिकशततमः आदिका सर्गः